तस्मादजायत तस्मादस्मा अजायन्त ये केचो भयादतः गावो हजगिरे तस्मादस्माज्जाता अजावयः तं यज्ञं वरहिकिप्रोक्तं पुरुषञ्जातमग्रतः तेन देवा अजयन्त साध्यानि कश्चये दुर्गं यदोः कल्पयन्नामुखं किमस्यासि किं बाहुं किमोदोपादा उच्यते ब्रह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदचयवैश्यः पद्म्याङ्गुंसोऽद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत ज्योतिर्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्याराशीरन्तरिक्षगुंसेश्वर्योः समवर्तता पृथिव्यां भूमिदिशः श्रोत्रा तथा लोकान् न कल्पयन्ना यत्पुरुषेण हविकादेवा जगमतर्वणा भजन्तो शासेदाज्ञां देवैर्महाशरथविः सप्ता जातं परिधयत्रे सप्ततमिकः कृताः देवा गजतन्तन्वानावनं पुरुषं पशुं वाजनेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यसन्नते अनाकं महिमानः स्वतन्त्रयत्र पूर्वे साध्याः सन्ति देवाः अद्यः संवृतः पृथ्वीरसा च विश्वकर्मणः समवर्तताग्रे तशतपाभिदधूपवेति तन्वर्तस देवत्वमाज्ञानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवनं तमसः परस्तात् तमेव विद्वातमेति नान्यः पन्था विजते यदाय प्रजापति शरति गर्भे अन्तर्जायमान बहुधा विजायते तस्य योनिं परिपश्यन्ते धेरा तस्मिन् न तस्तुर्भुवनानि